श्री परमात्मने नमः। श्रीमद्भगवद्गीता अथ करन्यासः। ॐ अस्य श्रीमद्भगवद्गीता माला मन्त्रस्य भगवान् वेदव्यास ऋषिः अनुष्टुप्छन्तः श्रीकृष्णः परमात्मा देवता। अशोच्यानन्वशोच्यस्त्वं प्रज्ञावादांश भाषसे इति बीजं सर्वधर्मान् परित्यज्य मामेकं शरणं व्रज इति शक्तिः। अहं त्वा सर्वपापेभ्यो मोक्षयिष्यामि मा शुच इति कीलकम्। नैनं छिन्दन्ति शस्त्राणि नैनं दहति पावक इत्यङ्गुष्ठाभ्यां नमः। न चैनं क्लेदयन्त्यापो न शोषयति मारुत इति दर्जनीभ्यां नमः। अच्छेद्योऽयमदाह्योऽयमग्लेद्यो शोष्य एव च इति मध्यमाभ्यां नमः। नित्यः सर्वगतस्तानुरचलोऽयं सनातन इत्यनामिकाभ्यां नमः। पश्य मे पार्थरूपाणि शतशोथसहस्रश इति कनिष्ठिकाभ्यां नमः। नानाविधानि दिव्यानि नानावर्णाकृतीनि च इति करतलकरपृष्ठाभ्यां नमः इति करन्यासः। अथ हृदयादिन्यासः। नैनं छिन्दन्ति शस्त्राणि नैनं दहति पावक इति हृदयाय नमः। न चैनं क्लेदयन्त्यापो न शोषयति मारुत इति शिरसे स्वाहा। अच्छेद्योऽयमदाह्योऽयमग्लेद्यो शोष्य एव च इति शिखायै वषट्। नित्यः सर्वगतस्तानुरचलोऽयं सनातन इति कवचाय हुम्। पश्य मे पार्थरूपाणि शतशोथसहस्रश इति नेत्रत्रयाय वौषट्। नानाविधानि दिव्यानि नानावर्णाकृतीनि च इति अस्त्राय पट्। श्रीकृष्णप्रीत्यर्थे पाठे विनियोगः।